विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते सर्वदा सर्वकार्येषु नास्तिदेशां मङ्गलम् येषां ते स्तो भगवान् मङ्गलायतं हरिः तदेव नित्यं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेवीं स्मरामि लाभस्ते शान्तिस्ते शास्त्रस्ते शान्तिराजयः येषां कलशामोदयस्तो विनाशनाः विनायकं ब्रह्माणं ब्रह्मविष्णुमहेश्वरं सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्रासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वेष्वारम्भकार्येषु त्रयस्य भुवनेश्वराः देवादिमङ्गलसिद्धिं ब्रह्मेशा न जनार्दनाः श्रीलक्ष्मीनारायणाभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः भारतीवायुभ्यां नमः उमामहेश्वराभ्यां नमः शचीपुरन्दराभ्यां नमः इष्टदेवताभ्यो नमः